सर्वेभ्यः अष्टाध्यायी कक्षार्थं स्वागतं। मंगलेन प्रारंभं कुर्मः। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ तृतीयोऽध्यायः। कीर्तना भगिनी अनुवदति वा? दृश्यते श्रूयते किल? दृश्यते श्रूयते। उणादयो बहुलम् उणादयो बहुलम् उणादयो बहुलम् भूतेऽपि दृश्यन्ते भूतेऽपि दृश्यन्ते भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः भविष्यति गम्यादयः भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् यावत् पुरा निपातयोर्लट् यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः विभाषा कदा कर्ह्योः विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायाम् किं वृत्ते लिप्सायाम् किं वृत्ते लिप्सायाम् लिप्स्यमानसिद्धौ च लिप्स्यमानसिद्धौ च लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लोडर्थलक्षणे च लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके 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 तुमुन्वुलौ क्रियायां क्रियार्थायां तुमुन्वुलौ क्रियायां क्रियार्थायां तुमुन्वुलौ क्रियायां क्रियार्थायां भाववचनाश्च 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 अण्कर्मणि च अन्कर्मणि च अन्कर्मणि च लृट्शेषे च लृट्शेषे च लृट्शेषे च लृटस्तद्वा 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 अनद्यतने लुट् अनद्यतने लुट् अनद्यतने लुट् पदरुजविषस्पृशोघं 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 सृस्थिरे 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 भावे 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 अकर्तरि च कारके संज्ञायां संज्ञायां
अकर्तरि चकार के संज्ञायाम्, अकर्तरि चकार के संज्ञायाम्। परिमाणाख्यायां सर्वेभ्यः परिमाणाख्यायाम् सर्वेभ्यः, परिमाणाख्यायाम् सर्वेभ्यः। इङश्च इङश्च इङश्च। धन्यवादाः कल्याणी भगिनी इतः परम् अनुवदति वा आम्। उपसर्गे रुवः उपसर्गे रुवः, उपसर्गे रुवः। समियुद्रुदुवः समियुद्रुदुवः, समियुद्रुदुवः। श्रीणीभुवोनुपसर्गे श्रीणीभुवोनुपसर्गे, श्रीणीभुवोनुपसर्गे। वौक्षुश्रुवः वौक्षुश्रुवः, वौक्षुश्रुवः। अवोदोर्नियः अवोदोर्नियः, अवोदोर्नियः। प्रेदृस्तुश्रुवः प्रेदृस्तुश्रुवः, प्रेदृस्तुश्रुवः। निरभ्योः पूल्वोः निरभ्योः पूल्वोः, निरभ्योः पूल्वोः। उन्योर्ग्रह उन्योर्ग्रह, उन्योर्ग्रह। कृधान्ये कृधान्ये, कृधान्ये। यज्ञे समिस्तुवः यज्ञे समिस्तुवः, यज्ञे समिस्तुवः। प्रेस्त्रो यज्ञे प्रेस्त्रो यज्ञे, प्रेस्त्रो यज्ञे। प्रथने वाव शब्दे प्रथने वाव शब्दे, प्रथने वाव शब्दे। छन्दो नाम्नि च छन्दो नाम्नि च, छन्दो नाम्नि च। उदिग्रहः उदिग्रहः, उदिग्रहः। समिमुष्टौ समिमुष्टौ, समिमुष्टौ। परिण्योर्नीणोर्द्यूताभ्रेषयोः परिण्योर्नीणोर्द्यूताभ्रेषयोः, परिण्योर्नीणोर्द्यूताभ्रेषयोः। परावनुपात्यय इणः परावनुपात्यय इणः, परावनुपात्यय इणः। द्युपयोश्येते पर्याये व्युपयोश्येते पर्याये, व्युपयोश्येते पर्याये। हस्तादाने चेरस्तेये हस्तादाने चेरस्तेये, हस्तादाने चेरस्तेये। निवासचितिशरीरोपसमाधानेष्वातेष्टकः निवासचितिशरीरोपसमाधानेष्वादेश्चकः, निवासचितिशरीरोपसमाधानेष्वादेश्चकः। समाधानेष्वादेश्च सो देयर्स अ स्लाइट सकार बीइंग हर्ड सो ट्राई टू प्रोनाउंस श एज मच एज पॉसिबल धन्यवादाः श समाधानेष्वादेश्चकः समानाधे समा समाधानेष्वादेश्चकः उत्तम धन्यवादाः नाउ दोस हु वांट टू रिसाइट प्रीवियस सूत्रस कैन रेज योर हैंड्स जस्ट अ मिनट
सूर्यनारायणन महोदय नमस्ते महोदय नमस्ते आई हैव टू रीड 1.4.51 आकथितञ्च गतिबुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणामपि कर्मकाणामणि कर्तासणौ दुर्क्रोरण्यतरस्यां स्वतंत्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रिस्वरान् प्राग्रिस्वरान्निपातः चादयो सत्वे प्राग्रीश्वरान्निपाताः प्राग्रीश्वरान्निपातः चादयो निपातात्वे महोदय इट इज नॉट निपातः इट इज निपाताः ओ इन दिस वर्जन ओके आई विल रिपीट प्राग्रीश्वरान्निपाताः चादयो सत्वे प्रादयः उपसर्गक्रियायोगे गतिश्च ऊर्यादिच्छिदाचश्च अनुकरणं चानिति परम् आदराणाधरयो सदसति भूषणेलम् अन्तरपरिग्रहे गणे मनसि श्रद्धा प्रतिघाते प्रतीघाते पुरोव्ययम् अस्तञ्च अच्चगत्यर्थवदेषु अदोनुपदेशे तिरोन्तर्घौ विभाषाकृयी तिरोन्तर्धौ फ्रॉम नेक्स्ट क्लास धन्यवाद धन्यवाद उत्तमतया उक्तम् अग्रिमं श्याम सुब्रह्मण्यन् महोदय नमस्ते महोदय वी आर 3 पीपल हियर विल बी टेलिंग 2020 ओके फ्रॉम अध्याय और विच पाद तृतीय अध्यायस्य द्वितीयः पादः 51 सूत्र ओके एकपञ्चाशत् आई कैन स्टार्ट लक्षणे कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक् अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य सुभग स्थूल पलित नग्नान्ध प्रियेषु च्वर्थेष्वच्वौ क्रियः क्रियकरणेख्युन् कर्तरि भुवः can you try the whole sutra with single breath आढ्य सुभग स्थूल पलित नग्नान्ध प्रियेषु च्वर्थेष्वच्वौ क्रियकरणेख्युन् okay you stopped after the padas but still no problem try to tell it at one go okay then next कर्तरि भुव किष्णुच कुखयौ स्पृशोनुद के क्विन ऋत्विक दध्रिक स्रग दिगुष्णि गंचु युजिक्रिंचांच क्रुंचांच त्यदादिषु त्यदादिषु दृशोनालोचने कंच सत्सु द्विष द्रुह दुह युज विद विदच्छिद जीनी राजाम उपसर्गे पिक्विप भजोन विहि कैन यू रिपीट दिस सूत्र जस्ट अ मिनट कैन यू रिपीट दिस सूत्र अगेन सत्सु द्विष सत्सु द्विष द्रुह दुह युज विद विदच्छिद जीनी राजाम उपसर्गे पिक्विप हियर विद भिदच्छिद सो हियर इट इज नॉट भिदच्छिद bhidachchida so if you see there is one cha extra here right so it is bhidachchida okay rest all are fine next bhajon vihi chandasi sahah vahascha
Kavya Purisha Purishye Shunyut Havye Nantaspadam Janasana Khanakramo Janasana Khanakramagamovit Ado Nanne Kravyecha Duha Kabghascha Mantre Shweta Vahok Vahok Thashas Purodasho Numin Ave Yajaha Mantresh Mantresh Veta Vaho Kashas Purodasho Nwin Ave Yajaha Vijupe Chandasi Ato Manin Kwanib Vanipascha Anye Bhyopi Drishyante Kripcha Stahakacha Supyajato Ninista Chilye Kartaripamane Prate Bahunama Bhikshniye Manaha Atmamane Khascha Bhute Karane Yajaha Karmani Hanaha Brahma Bruna Vritre Shukwip Bolan Chandasi Sukarma Papa Mantra Punye Shukriyaha Some Sunyaha Agnauche Mahodaya, just a minute. So here Vijupe Chandasi. So here after Vijupe Ekara is Dirgha. So give a little more time for that. Vijupe Chandasi. So, Vijupe just don't finish. Vijupe Chandasi. So okay. Give a little more. You can elaborate on that. Vijupe Chandasi. And last here, for everyone's notice, Sukarma Papa Mantra Punyeshu Kriyaha. When it's there, don't tell Punyeshu Kriyaha. So it is Punyeshu Kriyaha. So like this many places the same comes. I'm not able to remember other places, but many places like this punyeshu kriyaha, not exactly punyeshu, but kriyaha whenever comes. And before that, if there is any swara, like here it is ukara, then don't give a stress there. So it is not punyeshu kriyaha, it is punyeshu kriyaha. Okay. We should not be able to that is the Agnauche. Agnauche Karman Yajna Khyayam Karmani Nir Vikriyaha Drishehe Kunip Rajani Yudhi Kriyaha Sahecha Saptamyam Janirdaha Panchamyam Jhatav Upasargecha Sanyayam Anaukarmani Anyeshvapi Drishyate Nishta Suyajor Mani Jiriate Ratran Chandasi Litaha Khan Ajva Kwasuscha Bhashayam Sada Vasa Shruvaha Upevan Anashvan Anushtan Ascha Anuchan Ascha Lung Anadhyavad. Okay, here also Yudhik Kriyaha. Mami, you told properly, but for the notice for everyone, here also it is not Yudhik Kriyaha, it is Yudhik Kriyaha. So rest all were good. And here, wherever Visarga and it is followed by Ka, so you needn't have to split there. So you needn't have to tell Drishehe Kwanip. You can tell Drishehe Kwanip. So here also somewhere else. Litah Kanajwa. Litah Kanajwa. So you needn't have to split Litah Kanajwa. Litah Kanajwa. So comparatively, this Pada is a little difficult. So no problem. Extra effort is required to memorize this pada. Okay. So dhanyavadaha uttamataya uktam. Next Shankara Narayanan Ramaswami. Namaste Guruji. Namaste. Which pada? Tritiyadhyayasya tritiya pada from 41. Sorry, tell again. Dvitiya Dhyaya Tritiya Pada? Yes. Okay. Then okay. 41. Yatascha Nartha Varanam Panchame Vibhakta
साजन उपनाम भ्याम अर्चायाम सप्तम यप्रत प्रसिद्धोत्सुका भ्याम तृतीयाच नक्षत्र तलुपे प्रातिपदिकार्थ लिंग परिमाण वचन मात्र प्रथम संबोधन च सामंत्रितम एक वचनम संबुद्धे षष्ठे सहस न्याय वितर्थस्य करण अधिगर्थतये सांकर्मणे क्रियः प्रत्यत्न रुजार्थाणां भाव वचनानां अध्वर आयुषिनाथ जाति निपहण नाटक प्राथ पुषाम हिंसायां व्यवहारपण समर्थयो दिवस्तदर्थस्य भाषापसर्ग द्वितीया ब्राह्मण प्रेष्य ब्रुवार हविषा देवता संप्रदान यू कैन फिनिश द पाद जस्ट अनदर 10 सूत्र चतुर्थ्यर्थ बहुलं छिन्दति इदेश्च करण कृत्वार्थ प्रयोग कालाधिकरण कर्तृकर्मण उभय प्राप्तो कर्मणे तस्य च वर्तमान अधिकरण वाचनश्च अलकाव्यय निष्ठा खलर्थ तृणाम अगेणार भविष्यदाथ मर्ण्ययो कृत्याणां कर्तरिव तुल्यार्थे रतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थे चाशिष्यायुष्यमद्रभद्र सुख कुशल सुखार्थन्ते अनभेद इत्थं भूत यतश्च प्रेष्य ब्रुवोस्त्रयोदश इति द्वितीयाध्यायस्य तृतीयः पादः गुड लास्ट सूत्र चतुर्थी चाशिष्यायुष्य मद्र भद्र कुशल सुखार्थ इति सो देयर आर कॉम्बिनेशन ऑफ श शंकराश एंड षण्मुखाश सो दोस डिफरेंशिएशन should be made properly so practice it once again so you can tell it again next class okay dhanyavada next pragun vihan ram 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 mohanna ram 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 aham prathama adhyayasya dvitiya pade 1 to 25 vadami इतोपि प्रथमाध्यायस्य द्वितीयपादे एव अस्ति वा अस्तु अस्तु 1 to 25 वा किमुक्तवान् द्वितीयः पादः किल गाङ्गुटादिभ्योऽन्यनिट् विजयिट् विभाषोर्णोः सार्वधातुकम् अपित् प्रवण प्रथमं सूत्रं पुनः गाङ्गुटादिभ्योऽन्यनिट् ङिट् गाङ्गुटादिभ्योऽन्यनिट् ङिट् ङिट् ता ता नास्ति तथदधन ता गाङ्गुटादिभ्योऽन्यनिट् विजयिट् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिटकित् इन्दि भवतिभ्यां च मृड मृद गुध कुश क्लिश वद वसक्त्व रुद विद मृष मृड मृद मृड मृद मृद गुध कुश क्लिश वद वसक्त्व रुद विद मुष गृहि स्वपि पृच्छसं च इकोचल रुद विद मुष तत्र रुदविदमुषग्रहि तत्र पास् वा तत्र द्वित्वं वा कर्तव्यं रुदविदमुषग्रहि स्वपि पृच्छसंश्च रुदविदमुषग्रहि स्वपि पृच्छसंश्च स्वपि पृच्छसंश्च स्वपि पृच्छसंश्च इको झल् हलन्ताच्च लिङ्गसचावात्मन लिङ्गसचावात्मनेपदे लिङ्सिच लिङ्सच लिङ्सिच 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 लिङ्सिचावात्मनेपदेषु उश्च वा गमः हनस्सि च यमो गन्धने विभाषोपयमने स्थाघोरिच् नत्वा सेट् घोरिच्च नात्वो स्थाघोरिच्च
नाट निष्ठा सिंह स्विधि मिधि क्षिधि धृषः मृषस्तिति क्षायाम् उदुपधात् भावादि कर्मणान्यत् कर्मणोरन्यतरस्याम् पुंगत्वाच न उपधात् अलम् प्रवण अलम् तत्र अग्रिम एकनिमिषं मम अनुजः वदति अस्तु परम् एकनिमिषं भवान् पुनः तत्र अग्रिमपर्याये प्रथमाध्यायस्य द्वितीयं पादम् एव पुनः वदेत् अवगतं वा तत्र बहवः दोषाः आसन् सम्यक् अभ्यासं कृत्वा अग्रिमपर्याये यदा लभ्यते तदा पुनः एकविंशतिसूत्राणि सम्यक् वक्तव्यं तत्र पूर्वतन पाठान् शृणोतु तदनुसृत्य वदतु तत्र मध्ये मध्ये बहवः दोषाः आसन् अतः अथवा अत्र गत्वा तत्र आडियो अस्ति तत् श्रुत्वा तत्र अभ्यासं कर्तुं शक्यते अस्तु विहान् वदति वा विहान् राम राम अहं प्रथमाध्यायस्य प्रथमपादः 36 टु 45 वदामि 36 टु 45 वा अस्तु वदतु अन्तरं बहिर्योगोपसंज्ञानयोः स्वरादिनिपातमव्ययं तद्धितश्चात् सर्वविभक्तिः कृन्मे जन्तः त्वातो सुन्कसुनः अव्ययी भावश्च हि सर्वनामस्थानम् षुडनपुंसकस्य न वेत्ति विभाषा इज्ञः सम्प्रसारणम् राम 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 मोगण तत्र नवेति विभाषा पुनः वदतु नवेत्ति विभाषा तत्र नवेत्ति नास्ति नवेति द्वे अनन्तरं नवेति विभाषा वेति तत्र किम् अल्लि एळिबेड वेत्ति अन्त एळिबेड वेति नवेति तावदेव नवेति विभाषा अवगतं वा नवेति विभाषा ओके राम राम धन्यवादाः अस्तु समयः अतीतः अस्तु एकम् अनुमतिं दास्ये नागश्री गणेश यू आर् आन् सेल्फ् म्यूट् नमस्ते महोदय नमस्ते प्रथमाध्यायस्य तृतीयः पादः फ्रम् 40th सूत्र 41st सूत्र यस् वेव् पादविहरणे प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपह्रवेज्ञः अकर्मकाच्च अपह्रवेज्ञः अकर्मकाच्च सम्प्रतिभ्यामनाध्याने भासनोपसम्भाषा ज्ञानयत्य यत्न विमत्युपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे अनोरकर्मकात् विभाषाविप्रलापे अवाग्रह समः प्रतिज्ञाने उदश्चरः सकर्मकात् समस्तृतीयायुक्तात् दानश्च साचे चतुर्थ्यर्थे उपाद्यमः स्वकरणे न्याश्रुस्मृदृशांसनः नानोज्ञः प्रत्याङ्घ्यां श्रुवः शदेशितः म्रियते लुङ् लिङ्गोश्च पूर्ववत्सनः स्थापयामः म्रियते लुङ् लिङ्गोश्च अग्रिमपर्याये म्रियते लुङ् लिङ्गोश्च तः आरम्भं कर्तुं शक्यते धन्यवादः उत्तमतया धन्यवादाः समयः अतीतः कक्षायाः उपसंहारम् अत्र कुर्मः
येनाक्षरसमां नायमधिगं महेश्वर कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. अग्रिमकक्षायां पुनः मिलामः. सर्वेभ्यः नमस्काराः.